ॐ शन्नो मित्रस्तं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदायकर्तृभ्यो वंशऋषिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते वैवस्वताय मृत्यवे ब्रह्म विद्याचार्याय नचिकेतसे च। एकवारं प्रथममन्त्रस्य उच्चारणं कुर्मः। अन्यच्छ्रेयोऽन्यदुतैव प्रेयः अन्यच्छ्रेयोऽन्यदुतैव प्रेयः ते उभे नानार्थे पुरुषंसि नीतः। ते उभे नानार्थे पुरुषंसि तयोः श्रेय आददानस्य साधु भवति। तयोः श्रेयादानस्य साधु भवति। ईयतेऽर्थाद्यवुप्रेयो वृणीते एवं प्रथम मंत्र द्वारा श्रेयः प्रेयः इति एतदुभयम् अस्माकं पुरतः भवति। तदपि कथम् अस्माकं पुरतः भवति द्वितीय मंत्र द्वारा सूचयिष्यते। एतयोर्मध्ये एकं जगतः सुख संपत्त्यर्थम अर्थात जगत प्राप्ति निमित्तम, द्वितीयं संसार विमुक्ति निमित्तम इति मार्गद्वयम्। एतदुभयमपि पुरतः अस्ति। श्रेयः प्रेयः इति सामान्यतः सर्वेषां पुरतः। ये
किञ्चिदपि अध्ययनं कुर्वन्ति शृण्वन्ति किञ्चित् शास्त्रसङ्गः अस्ति ते तु स्वाभाविकतया एतद्विषये जानन्ति अन्ये श्रुत्वा अपि अवगच्छन्ति द्वयोः मध्ये किं हितकरं कल्याणकरं किम् अहितकरम् इति एवं पश्यामः चेत् स्वाभाविकः प्रश्नः उद्भवति शास्त्रं यदा स्पष्टतया एवं वदति तथापि जनाः किमर्थं प्रेयः एव गृह्णाति इति संशयः एतस्य उत्तरं यमराजः स्वयमेव वदन् अस्ति अग्रिममन्त्रद्वारा तस्मात् पूर्वं भाष्ये किञ्चित् संगति अस्ति संगतिं पश्यामः यद्युभे अपि कर्तुं स्वायत्ते पुरुषेण यत्युभेऽपि कर्तुं स्यायत्ते पुरुषेण किमर्थं प्रेय एव आदत्ते बाहुल्येन लोकः इत्युच्यते किमर्थं बाहुल्येन लोक इत्युच्यते सत्यं स्वायत्ते तथापि सत्यं स्वायत्ते तथापि साधनतः फलतश्च मन्दबुद्धीनां साधनतः फलतश्च मन्दबुद्धीनां दुर्विवेकरूपे सति दुर्विवेकरूपे सति व्यामिश्रीभूते इव मनुष्यं पुरुषं व्याप्तिभूते पुरुषं एतः उभे अपि कर्तुं स्वायत्ते एतदुभयमपि कर्तुं स्वायत्ते अर्थात वयं स्वतंत्रतया यदिच्छामः कर्तुं शक्नुमः श्रेयसः प्राप्तिनिमित्तम् उत प्रेयसः प्राप्तिनिमित्तं यथा अस्माकम् इच्छा तदनुसारं वयं तत्प्राप्तये प्रयत्नं कर्तुं शक्नुमः अतः यद्युभे अपि कर्तुं स्वायत्ते पुरुषेण अर्थात पुरुषः स्वतंत्रतया कर्तुं शक्नोति उभयमपि एवं चेदपि किमर्थं प्रेयः एव आदत्ते एवं अस्ति चेदपि प्रेयसः प्राप्त्यर्थमेव किमर्थं प्रयासं करोति बाहुल्येन लोकः इत्युक्ते अधिकांशतया सर्वे जनाः किमर्थं प्रेयसः प्राप्त्यर्थमेव प्रयतन्ते एवम् अस्ति चेदपि जानन्नपि श्रुत्वा अपि एकं संसार विमोक्षार्थमस्ति अपरं संसारे एव पातयति संसारात् विमुक्तिः एव श्रेया तथापि किमर्थं जनाः संसारे पतितुमेव गच्छन्ति तादृशान् विषयान् तत्कर्म तादृशमेव किमर्थं कुर्वन्ति इति एवम् आशयः एतस्य उत्तरम् अत्र अग्रिममन्त्रे भगवान् भाष्यकारः अपि उत्तरति सत्यं स्वायत्ते एतत् सत्यमस्ति एतयोः किं कर्तुं वयम् इच्छामः तत् कर्तुं शक्नुमः स्वतन्त्रता अस्ति
स्वतंत्र द्वयोः स्वातन्त्र्यमस्ति यदिच्छति स्वीकर्तुं शक्नोति तथापि साधनतः फलतश्च मंदबुद्धीनां दुर्विवेकरूपे सति द्वयोः मध्ये भेदः अस्ति साधनतः फलतश्च साधनतः इत्युक्ते अनुष्ठानतः एकस्मिन् एतस्य अनुष्ठानं यदस्ति तत् फलतः इति एतस्य अभिप्रायः अस्ति श्रेयः प्रेयसोः साधनरूपत्वात् इति ज्ञातव्यम् श्रेयः प्रेयः एतत् अतः एतस्य कृते उदाहरणं यथा प्रेयः अस्ति तर्हि प्रेयसः साधनानि कर्माणि अनुष्ठानम् उपासनाः तस्य प्राप्ति स्वर्गलोकादयः अर्थात तस्मिन् विषये आकर्षणम् प्रेयसः विषये यथा तथैव श्रेयसः विषये अपि श्रेयः अस्ति श्रेयसः प्राप्त्यर्थं प्रयासः श्रवणं मननं निदिध्यासनं तद्विषये ज्ञानम् परन्तु द्वयोः मध्ये श्रेयसः विषयः यः अस्ति सः विषयः सूक्ष्मः अस्ति अतः दुर्विवेकिनां कृते तत् सरलं नास्ति ये विवेकिनः सन्ति तद्विषये विचारं कुर्वन्ति विचारसामर्थ्यमस्ति ते तत् अवगन्तुं शक्नुवन्ति तत् स्वीकुर्युः परं ये अविवेकिनः सन्ति अर्थात् सामान्य जनानां कृते एतस्मिन् विषये विचारः विमर्शः विवेकः दुष्करः अस्ति अतः तादृशाः ये दुर्विवेकिनः सन्ति तेषां कृते दुर्विवेकरूपे सति तत्र विवेकं कर्तुं तेषां तत्र गतिः स्वाभाविकतया न भवति किमर्थं यतः एतदपि समीचीनं तदपि समीचीनम् एकं प्राप्तुं प्रयतते जगत् प्राप्तुं यदा प्रयतते संसार निवृत्त्यर्थं यदा प्रयतते द्वयोः मध्ये भेदः अस्ति एकस्य प्रयासस्य फलं जगत् संसारः अपरस्य प्रयासस्य फलं संसारात् निवृत्तिः अतः कदाचित् एतत् कदाचित् तत् यथा उभय नौकायां पादौ स्थापयति जनः तद्वत् उभयमपि कर्तुं प्रयतते तदपि आवश्यकम् एतदपि आवश्यकम् एतत् कृत्वा तदपि प्राप्यते अतः व्यामिश्रीभूते इव इत्युक्ते विचार्यमाणे सति तमः प्रकाशवत् विरुद्ध स्वभावयोः एतयोः द्वयोः स्वभावः अंधकार प्रकाशवत् अस्ति व्यामिश्रीभूतः अस्ति एतस्मात् कारणात् अत्र एतस्मिन् विषये निर्णयं कर्तुं कठिनं भवति अर्थात् द्वयोः सह अनुष्ठानं तु यद्यपि न शक्यते किमर्थं स्थितिगति इव अस्ति एकस्य विषयः संसारस्य प्राप्तिः एकस्य विषयः संसारस्य निवृत्तिः यदि निवृत्त्यर्थं प्रयासं करोति तर्हि संसारः कथं प्राप्यते यदि प्राप्त्यर्थं प्रयासं करोति तर्हि निवृत्तिः कथं भवति अतः एकस्मिन् एव यद्यपि द्वयोः अनुष्ठानं संभवति
तथापि एकस्मिन् काले एकस्यैव अनुष्ठानं कर्तुं शक्नोति। पुनः एकवारं स्वर्गादि प्राप्तुं प्रयासं करोमि, अनन्तरं मोक्षस्य कृते प्रयासं करोमि, पुनः स्वर्गस्य कृते प्रयासं करोमि, तदपि न शक्यते। आदौ जगतः ये विषयाः सन्ति तद्विषये प्रयासं कर्तुम् इच्छति करोतु, परन्तु एकवारं जगतः असारत्वं यदा ज्ञातं, जगति सारः नास्ति इति यदा ज्ञातं, तत्त्वं नास्ति इति यदा ज्ञातं, तदनन्तरं तद्विषयकः प्रयासः स्वयमेव निर्गच्छति। अतः स्वाभाविकतया पुनः द्वितीयः अपरः मोक्ष हेतुत्वं यः प्रयासः भवति मोक्ष हेतुत्वे, सः प्रयासः तदेव अग्रे सततं भवति। पुनः अग्रे किंचित् कालं स्वर्गप्राप्त्यर्थमपि प्रयासः इति न संभवति। अतः द्वयोः मध्ये कश्चन एषः यः भेदः अस्ति, सः भेदः स्वाभाविकतया सर्वेषां कृते स्पष्टः न भवति। अतः मनुष्यः तथा व्यवहरति। कदाचित् किं चिन्तयति, कर्माणि करोमि, कर्माणि कृत्वा दानं दास्यामि, दानेन पुण्यं प्राप्स्यते। सत्यमस्ति, दानेन पुण्यं प्राप्स्यते, परन्तु तस्मात् जगतः प्राप्तिः एव अस्ति। पुण्यं प्राप्य अपि पुण्यस्य भोगाय तादृशलोकस्य प्राप्तिः संभवति। तादृशविषयस्य विषयभोगस्य फलस्य प्राप्तिः संभवति। अतः यथा पापम् अस्माकं कृते अनुपयुक्तमस्ति, तथैव पुण्यमपि मोक्षस्य कृते अनुपयुक्तमेव अस्ति। पापम् आचर्य पापानि कृत्वा यथा पापलोकानां प्राप्तिः भवति, पुण्यानि कृत्वा पुण्यलोकानां प्राप्तिः भवति। पापलोको वा पुण्यलोको वा उभयमपि संसारान्तर्गतमेव अस्ति। अतः एतत् बहु स्पष्टतया न अवगच्छन्ति इति कारणतः किं भवति, अस्माकं पुरतः का स्थितिः भवति इति मंत्रद्वारा सूच्यते। मंत्रं पश्यामः। श्रेयश्च प्रेयश्च मनुष्यमेतः, श्रेयश्च प्रेयश्च मनुष्यमेतः, तौ सम्परीत्य विविनक्ति धीरः, तौ तौ सम्परीत्य विविनक्ति धीरः, श्रेयो हि धीरो विप्रेयसो वृणीते, श्रेयो हि धीरो विप्रेयसो वृणीते, श्रेयो मन्दो योगक्षेमाद् वृणीते, श्रेयो मन्दो योगक्षेमाद् वृणीते, मनुष्यमेतत् तौ सम्परीत्य विविनक्ति धीरः, यो हि धीरो विप्रेयसो वृणीते, प्रेयो मन्दो योगक्षेमाद् वृणीते। श्रेयः च प्रेयः च मनुष्यम् एतः, तौ सम्परीत्य विविनक्ति धीरः, श्रेयः हि धीरः अभि प्रेयसः वृणीते, प्रेयः मन्दः योगक्षेमात् वृणीते। अन्वयं पश्यामः। श्रेयश्च प्रेयश्च मनुष्यमेतः,
श्रेयश्च प्रेयश्च मनुष्यम एतः। एतः इति आ उपसर्ग पूर्वक आंग पूर्वक इण गतौ धातु अस्ति इतः। इतः इत्युक्ते प्रथम पुरुषस्य द्विवचनम् अस्ति। एति इतः यन्ति इति रूपाणि इण गतौ धातुः। अतः इतः आ पूर्वकम इतः एतः इति प्रयोगः, अर्थात आगच्छन्ति। तो श्रेयश्च प्रेयश्च मनुष्यम एतः। धीरः तौ संपरीत्य विविनक्ति। धीरः तौ संपरीत्य विविनक्ति। धीरः हि श्रेयः अभिवृणीते। अभि इति उपसर्गः अस्ति, उपसर्गं वृणीते इति क्रियापदेन सह योजयामः। वेदेषु एवं प्रयोगाः भवन्ति। उपसर्गाः पृथक् भवन्ति, धातवः पृथक् भवन्ति, क्रियापदानि, परन्तु अन्वयकरण समये ते उपसर्गाः क्रियापदैः सह धातुभिः सह आनेतव्याः भवन्ति। अतः अभिवृणीते। धीरः हि श्रेयः प्रेयसः अभिवृणीते। मंदः योगक्षेमात् प्रेयः वृणीते इति अन्वयः। श्रेयश्च प्रेयश्च मनुष्यमेतः, अर्थात सर्वेषां मनुष्याणां पुरतः, सर्वलोकानां समक्षं, सर्वेषां समक्षं श्रेयः प्रेयः एतौ उभौ अपि स्वाभाविकतया आगच्छन्ति। इदानीं यः विवेकं करोति, विचारं करोति, सः विचारपूर्वकं प्रवर्तते। यः बहुविचारं न करोति, केवलं मनसः इच्छानुसृतं, मनः यथा इच्छति, याः आकांक्षाः इच्छाः भवन्ति तदनुसारं सः प्रयासं करोति। स्वाभाविकतया विवेकं विना सर्वेषां मनुष्याणां गतिः तु तादृशविषयेषु एव भवति यत्र तस्य रसः उत्पद्यते। रसः तदा एव उत्पद्यते यत्र किमपि तस्य आकर्षणं भवति। आकर्षणं तदर्थमेव भवति तत्प्राप्य अहं सुखी भविष्यामि इति विचिन्त्य एव सः जगतः पदार्थेषु रमति, तत्रैव तस्य रमणम्। परन्तु यः विचारं करोति, विवेकी, चिन्तयति एतेषां पदार्थानां किम् अस्तित्वम्, एतेषां सर्वेषां पदार्थानां भोगद्रव्याणां स्वर्गादिलोकानामपि कियत् कालपर्यन्तं सुखं दातुम् अस्माकं कृते सामर्थ्यं, पुनः कथं प्राप्यन्ते। स्वाभाविकतया विचारं करोति तदा यावत् भाग्यं तावदेव प्राप्तुं शक्यते। भाग्यस्य निर्माणं कथं कर्तुं शक्यते? भाग्यस्य निर्माणं पुण्यकर्मणा। पुण्यकर्माणि पुण्यं कर्मणां द्वारा, कर्मणा कर्मभिः। अतः तन्निमित्तं कर्माणि। एवं कर्मसु प्रवृत्तिं प्राप्य पुण्यकर्मणां कर्मणा पुण्यं सः अर्जयति। तैः पुण्यैः तादृशफलानां प्राप्तिः, पुनः तेषां भोगः। अतः यावन्ति पुण्यानि तावदेव तस्य स्थितिः इति एकम्। द्वितीयं, वस्तूनां स्वाभाविकतया स्थितिः कथमस्ति। अतः
बहुकालं नास्ति, नष्टं भवति। स्पष्टमस्ति यत् किमपि उत्पद्यते, उत्पाद्यं, प्राप्यं, आप्यं, विकार्यं, संस्कार्यं यत् किमपि अस्ति तत् तावत् कालमेव अस्ति, किञ्चित् कालमेव, अनन्तरं विनश्यति एव। जातस्य हि ध्रुवो मृत्युः, निश्चयेन नश्यति, तन्न तिष्ठति। अतः जगतः सर्वपदार्थानां विनाशः इति स्वाभाविक प्रक्रिया अस्ति। एवं चेत् कदा पर्यन्तम्, अर्थात् प्रत्येकमपि पदार्थः विनाशी अस्ति। एतत् सर्वं यः चिन्तयति, विचारं करोति, सः एव अन्यथा चिन्तयितुं शक्नोति। तादृशं किमस्ति येन सदा सर्वदा अहं सुखी भवामि। एतैः विषयैः किञ्चित् कालं सुखम्, अनन्तरं पुनः दुःखमेव। प्राप्तुं दुःखं, विषयाणाम् अर्जने दुःखं, प्राप्तं चेत् रक्षणे दुःखं, भोगे दुःखम्, एवं दुःखमेव सम्भवति, दुःखमेव भवति। आहत्य यदा एतेन प्रकारेण यः कश्चन विवेकं करोति सः धीरः इति उच्यते। अर्थात् धीरः कश्चन तौ संपरीत्य विविनक्ति। तौ इत्युक्ते श्रेयश्च प्रेयश्च इति विषयद्वयं संपरीत्य, संपरीत्य इत्युक्ते सम्यक् आलोच्य उत्तमतया विचारं कृत्वा विविनक्ति, पृथक् करोति। सर्वेषां लोकानां पुरतः श्रेयः प्रेयः उभयमपि आगच्छति एव, व्यामिश्री रूपेण आगच्छति इति भाष्ये उक्तम्। अर्थात् मिलित्वा एव, सम्मिल्य एव आगच्छति। एवं विवेकपूर्वकं द्वयोः पृथक्करणं कश्चन विवेकी धीरः करोति। यदा पृथक् करोति तर्हि कथं पृथक् करोति? धीरः हि श्रेयः प्रेयसः अभिवृणोति। प्रेयः इति एकः, श्रेयः इति अपरः। प्रेय अपेक्षया, प्रेयसः अपेक्षया श्रेयः एव श्रेयस्करम् इति विचिन्त्य यः धीरः अस्ति सः अभिवृणीते, श्रेयसः वर्णं करोति। यः मंदः अस्ति, अविवेकी, विवेकं कर्तुं सामर्थ्यं नास्ति, सः योगक्षेमात्, योगक्षेम दृष्ट्या कस्य वर्णं करोति? प्रेयसः वर्णं करोति इति। अत्र एते ये धातवः बहु महत्वपूर्णाः सन्ति। विविनक्ति विचिर पृथक् करणे धातुः अस्ति, तत्र विवेकार्थम्। अभिवृणीते अर्थात सम्यक्तया तस्य वर्णनं करोति, तदर्थं संपरीत्य विविनक्ति इति उक्तम्। उत्तमरीत्या विचारं कृत्वा इति। एवं एते धातवः अपि अर्थवैशिष्ट्यं सूचयन्ति। भाष्यं पश्यामः, भाष्येन सह अर्थमपि पश्यामः। संगति अनन्तरं मनुष्यं पुरुषम् इति यदुक्तं तदनन्तरं एतः प्राप्नुतः, एतः प्राप्नुतः श्रेयश्च प्रेयश्च, श्रेयश्च अतः हंसः इव अंभसः,
अतः पयः पयः तौ श्रेयः प्रेयः पदार्थौ तौ संपरीत्य सम्यक् संपरीत्य मनसा आलोच्य मनसा गुरुलाघवं विविनक्ति पृथक् करोति धीरः धीमान् धीरः श्रेयश्च प्रेयश्च उभयमपि उभौ पुरुषं मनुष्यं एतः प्राप्नुतः अर्थात पुरुषं प्राप्नुतः इत्युक्ते पुरुषः तत्प्रति गच्छति इति न ते स्वयमेव पुरुषं प्रति तौ स्वयमेव पुरुषं प्रति आगच्छतः अर्थात अस्माकं पुरतः अस्माकं समक्षं स्वाभाविकतया तौ उपस्थितौ भवतः इति अभिप्रायः अतः हंसः इव अंभसः पयः यथा हंसः अंभसः पयः विविनक्ति अंभसः इत्युक्ते जलात् यथा जलात् पयः क्षीरं हंसः पृथक् करोति अतः नीरक्षीरविवेकः इति न्यायः अस्ति प्रसिद्धः न्यायः नीरक्षीरविवेकं करोति अर्थात हंसः नीरं नीरं त्यक्त्वा क्षीरं क्षीरं पिबति यद्यपि तत्र तस्मिन् जले मिश्रणमस्ति द्वयोः मिश्रणं चेत् स्वाभाविकतया पृथक्करणं बहु यथा सरलं तथा नास्ति अर्थात यथा अन्ये पक्षिणः नीरात् जलात् क्षीरं पृथक् कर्तुम् असमर्थाः तथैव अविवेकिनः श्रेयः प्रेयः इति उभयं यदस्ति द्वयोः पृथक्करणम् अविवेकिनः अपि कर्तुं न सम्भवन्ति तद्वत् परं यथा हंसाः तथैव धीराः धीरपुरुषाः विवेकिनः ते तत् कर्तुं शक्नुवन्ति अतः अत्र उदाहरणं दत्तं हंसः इव अंभसः पयः अर्थात अंभसः पयः यथा हंसः पृथक् करोति तद्वत् तौ श्रेयः प्रेयः अर्थात एतौ द्वौ पदार्थौ संपरीत्य सम्यक् परिगम्य अर्थात प्रतिपदार्थं सम्यक्तया अवगमनम् तेषां स्वभावः साधनं फलं फलस्य परिणामः इति सम्यक् अपि परिगम्य अवगत्य इत्युक्ते मनसा सम्यक्तया आलोच्य आलोचनं कृत्वा द्वयोः स्वभावं सम्यक् ज्ञात्वा सम्यक्तया आलोच्य इत्युक्ते किं गुरुलाघवम् अर्थात कुत्र गौरवं वर्तते कुत्र लाघवं वर्तते किं स्वीकुर्मः चेत् संसारे पतनं जन्म मृत्युः किं स्वीकुर्मः चेत् संसारात् बहिर्गच्छामः संसारतरणं संसारे पतनं संसारात् तरणम् इति उभयं तत्र द्वयोः मध्ये गौरवं किं संसारतरणं लाघवं किं संसारे पतनम् अतः गुरुलाघवं मनसा सम्यक् द्वयोः महत्त्वं
इति महत्त्वे अपि कस्य अधिकं महत्त्वं किम् अति उत्तमं किं योग्यम् इति सम्यक्तया विविनक्ति। विविनक्ति इत्युक्ते पृथक् करोति। एवं धीरस्य स्वरूपं। तो धीरः, धीरः इत्युक्ते किम्? धीरस्य कृते आचार्याः बहवः बहुविधं व्याख्यानं कुर्वन्ति। उदाहरणं यथा प्रसिद्धम् उदाहरणमस्ति, विकार हेतौ सति न विक्रियन्ते चेतांसि येषां त एव धीराः इति शास्त्रवचनमस्ति। विकार हेतौ सति न विक्रियन्ते चेतांसि येषां त एव अर्थात ते एव धीराः। जीवने महत्वपूर्णं वाक्यमस्ति। सदा सर्वदा यदा यदा अस्माकं धैर्यं गच्छति, सांसारिकं विषयं सर्वं दृष्ट्वा, तदा एतद् वाक्यं स्मरणीयम्। अर्थात अहं धीरः इति चिन्तनीयं। कथमिति? विकार हेतौ सति, अर्थात विक्रियां प्राप्तुं बहूनि कारणानि अस्माकं पुरतः विद्यमानि सन्ति। स्वाभाविकमस्ति। वयं नगरे भवामः, तस्मिन् नगरे जनानां सौकर्यं, सुखं, समृद्धिं, व्यवहारः, धनम्, अर्थात संसारे एव अधिकाधिकं गन्तुं, तत्र निमज्जनं कर्तुम् एव अवसराः सन्ति। तथापि तत्र विकार हेतौ सति, अर्थात विकार निमित्तं विकारं प्राप्तुं बहवः हेतवः सन्ति, बहूनि कारणानि सन्ति। तथापि न विक्रियन्ते चेतांसि येषाम्, अर्थात येषां जनानां, येषां मनुष्याणां, साधकानां चेतांसि इत्युक्ते मनांसि, मनः, हृदयं न विक्रियन्ते, विकारं न प्राप्नुवन्ति। पुरतः सर्वविधः विकारः अस्ति, तथापि उदाहरणं यथा यत्र सः वसति तत्र सर्वे मद्यपाः सन्ति। तेषु स्थित्वा यदि सः मद्यपानं न करोति तर्हि सः धीरः इति। अर्थात मद्यरूप विकार मध्ये अपि स्थित्वा सः मद्यात् विनिर्मुक्तः, मद्य विकाररहितः। सर्वे धूम्रपाः सन्ति, तेषां मध्ये स्थित्वा अपि सः यदि तं विकारं न स्पृशति तर्हि सः विवेकी, धीरः। एवं संसारे सर्वमपि आकर्षणं, प्रलोभनम्, एतत् सर्वं वस्तुतः नचिकेतसः कृते यमराजः वदन्नस्ति भवान् एतादृशः धीरः इति। अन्वयः तत्र गमिष्यति। इत्युक्ते यथा यमराजः नचिकेतसः कृते सर्वं यच्छन्नासीत्, सर्वं प्रयच्छन्नासीत्, तत् सर्वं किम् आसीत्? विकारकार्याणि एव आसन्। जगतः प्रलोभनं सर्वं मनसः विकारार्थमेव। परन्तु नचिकेताः यथा विकारं न प्राप्तवान्, तथैव धीरः यः कश्चन अस्ति सः जगति एवं सर्वविकारेषु विकाराणां मध्ये स्थित्वा अपि तस्य मनः पवित्रमेव तिष्ठति, विकारं न प्राप्नोति। अतः विकार हेतौ सति न विक्रियन्ते चेतांसि येषां ते एव धीराः, ते धीराः इति उच्यन्ते। अपरापि व्याख्या अस्ति, विषयग्रहणे धियं राति इति धीरः। धियं राति इति धीरः, अर्थात बुद्धिं, धैर्यं सः स्थापयति, गृह्णाति। विषयग्रहणे इत्यर्थः, अर्थात कः विषयः, तस्य कः प्रभावः, तेन
जीवने किं भविष्यति, कीदृशः प्रभावः भविष्यति इति सर्वं विचिन्त्य तस्य विषयस्य ग्रहणं करोति। अर्थात जीवने यदि दुष्प्रभावं जनयति अथवा इदानीम् आदौ सुखं जनयति अनन्तरं दुःखं जनयति इति विचारं करोति चेत् त्यजति। एवं धैर्यपूर्वकं यः व्यवहरति धियं राति इति धीरः। कस्मिन् विषये धियं राति? विषयग्रहणे। विषयग्रहणे धियं राति इति धीरः इति व्याख्या। धत्ते इति धीरः, यः धरति धारणं करोति, धैर्यं यः धैर्यं धत्ते सः धीरः इति उच्यते। धत्ते इत्युक्ते देहेन्द्रिय मन आदीनि धत्ते इति धीरः। देह इंद्रिय मन इत्यादि एतत् सर्वं यः धारयति सोऽपि धीरः इति उच्यते। तत्सर्वं धारयित्वा अपि सः मनसः अनुसारं न व्यवहरति, तत्र स्वहृदयं योजयित्वा चिन्तयति, हृदयं पुरतः संस्थाप्य चिन्तयति। अपरापि व्याख्या अस्ति धीमान् इति धीरः। यः धीमान् अस्ति, धीमान् इत्युक्ते प्रज्ञावान् ध्यानवान् अस्ति, सः धीरः इति उच्यते। एवं धीरस्य व्याख्या अस्ति। अत्र धीरः इति शब्दस्य एवं अस्माभिः अर्थः चिन्तनीयः। सः धीरः तत्र गुरुलाघवम् इति सर्वं विविनक्ति, सर्वमपि पश्यति, विचारं करोति। अग्रे विविच्य च श्रेयो हि विविच्य श्रेयो हि श्रेयः एव अभिवृणीते। श्रेयः श्रेयसः अभ्यर्हितत्वात्। कः असौ धीरः? यस्तु मंदः अल्पबुद्धिः सः विवेकासामर्थ्यात् योगक्षेमात् योगक्षेम निमित्तम् शरीराद्युपचय रक्षण निमित्तम् इति एतत् प्रेयः पशुपुत्रादिलक्षणम्। वृणीते विविच्य च श्रेयः हि, अर्थात सम्यक विवेकं कृत्वा विचारं कृत्वा श्रेयो हि अर्थात श्रेयः एव, हि एतस्य अर्थः प्रदत्तः एव, श्रेयः हि नाम श्रेयः एव अभिवृणीते कस्मात् प्रेयसः अभ्यर्हितत्वात्, अर्थात प्रेयसः यत् अभ्यर्हितमस्ति, यत् प्राप्तुं सम्यक् दृश्यते, तस्मात् प्रेयसः इत्युक्ते प्रेयोपेक्षया श्रेयसः फलसाधनाभ्याम् उत्तमत्वादि इत्यर्थः। प्रेय अपेक्षया, प्रेयसः अपेक्षया श्रेयसः फलम् उत्तममस्ति, साधनमपि उत्तममस्ति। अतः अभ्यर्हितत्वात् इत्युक्ते तदेव प्राप्तुम् इच्छति। किं? श्रेयसः प्रेयसोः मध्ये, प्रेयसोः मध्ये, द्वयोः मध्ये किम् उत्तमम् इति विचारं कृत्वा तदेव तस्य कृते अभ्यर्हितम्
अर्थात तदेव तत्प्राप्तुं सः इच्छति। अतः प्रेयसः अपेक्षया श्रेयः एव अभ्यर्हितत्वात् अभिवृणीते, तदेव सः तस्यैव वर्णनं करोति इत्यर्थः। यः एवं श्रेयसः वर्णनं करोति सः कीदृशः अस्ति? कः असौ? धीरः, सः धीरः इति। एतस्मात् विपरीतं यस्तु मंदः, मंदः इत्युक्ते अल्पबुद्धिः, सः विवेक असामर्थ्यात्, विवेकं कर्तुं तस्मिन् सामर्थ्यं नास्ति। अतः विवेक असामर्थ्यात् योगक्षेमात्, योगक्षेम निमित्तं, योगक्षेम दृष्ट्या योगक्षेम निमित्तम अर्थात शरीराद्युपचय रक्षण निमित्तम, शरीरादीनाम उपचय रक्षणम अर्थात शरीरम स्वस्थं तिष्ठेत्, सम्यक्तया भवेत्, बहु स्थूलः न भवेत्, बहु कृशः अपि न भवेत्। इदानीं सर्वेषां कृते समस्या। एवं बलमपि भवेत्, निर्बलः न भवेत्, बुद्धि भवेत्, बुद्धिमान्द्यमपि न भवेत्। एवं तादृशमेव सर्वं तस्य चिन्तनम्। अतः शरीरादि उपचय रक्षण निमित्तम् इति प्रेयः इत्युक्ते देहेन्द्रियाणां सुख साधनं सर्वं प्राप्तुम् इच्छति। मनसः सुखार्थं, बुद्धेः सुखार्थं, देहस्य सुखार्थं, देहस्य रक्षणार्थं, एतस्य देहस्य कृते यत्किमपि आवश्यकं तत्सर्वं सः भुङ्क्ते। औषधम् आवश्यकम्, औषधं गृह्णाति। यदि देहः, देहस्य उपरि शाइनिंग आनेतुं क्रीम इत्यादि गृह्णाति, तस्य उपयोगं करोति। केशाः श्वेताः सन्ति, न रोचन्ते, कृष्णवर्णीयं करोति, तदर्थमेव प्रयासः। अर्थात देह रक्षणार्थं देहद्वारा सुखं प्राप्तुम् इत्यर्थः। यथा देहद्वारा तथा इन्द्रियद्वारा अपि। इत्युक्ते पशुपुत्रादि लक्षणम्। प्रेयः इत्युक्ते पशुपुत्रादि स्वरूपम्। पशु अर्थात संपत्ति, पुत्रः इत्युक्ते संततिः, आदिपदेन संपूर्णं यदिच्छति तत्सर्वं, वैभवं, सुख समृद्धिः, एतत् सर्वं एतद् रूपमेव प्रेयः अस्ति। अर्थात संसार रूपं जगत् रूपं प्रेयः अस्ति। तदेव वृणीते, तस्य एव चयनं करोति। कः? यः मंदः, यः धीरः नास्ति इति सः। एवं एतयोः द्वयोः मध्ये अत्र द्वयोः स्वाभाविकतया जनानां पुरतः उपस्थितिः भवति। तयोः मध्ये जनाः यदि विचारं कुर्वन्ति चेत् कति जनाः विचारं कुर्वन्ति, कति जनाः विवेकं कुर्वन्ति। विवेकं कृत्वा पुनः निर्णयपर्यन्तं गच्छन्ति चेत् कति जनाः गच्छन्ति। एवं कश्चन एव तथा निर्णयं कर्तुं शक्नोति। तस्मात् सः एव धीरः इति उच्यते, यः एतस्मिन् काले, अर्थात उदाहरणं यथा कलियुग कालखण्डः अस्ति। कलियुग कालखण्डे प्रतिपदं पश्यामः चेत् गर्तः एव अस्ति, अथवा सर्पिणी, सर्पिणी इत्युक्ते यत्र पतनं कर्तुं स्थानं, सर्पिणी एव सर्वत्र। पादं स्थापयति, पतति, स्खलनं भवति। व्यक्तीनां विषये अपि पश्यामः चेत् कुत्र श्रद्धां कर्तुं शक्नुमः, कुत्र विश्वासं कर्तुं शक्नुमः। ये येषाम् उपरि अत्यन्तं विश्वासः भवति ते अपि विश्वासघातं कृत्वा गच्छन्ति। इत्युक्ते एतस्मिन् युगे स्वस्थतया जीवितुं
यदि सावधानः नास्ति तर्हि न शक्यते। जनाः तथा सन्ति, ते स्वपरिवारस्यपि विक्रयणं कर्तुं सिद्धाः भवन्ति, देशस्यपि विक्रयणं कर्तुं सिद्धाः जनाः। एतादृशजनानां मध्ये प्रत्येकमपि जनं पश्यामः चेत् स्वाभाविकतया सः स्वाभाविकतया किम् इच्छति, सः तस्य इच्छां पश्यामः चेत् यदि विवेकः अस्ति चेत् तस्मात् जुगुप्सा भविष्यति, घृणा भविष्यति। अरे रे कीदृशाः जनाः, तत्र एतादृश लोके स्थित्वा स्वस्य इत्युक्ते आत्मनः रक्षणम् इति धैर्यस्यैव कार्यमस्ति, सामान्यं नास्ति। अतः उच्यते सत्सङ्गमे श्रीशकथासुधायाः पानेन तृप्यन्त्यहनिप्रकाशम् तुष्यत्यथायं मदिरेक्षणानां बिम्बाधरास्वादनतो निशीथे। एवं सुखत्वेन समानभावात् श्रेयस्तथा प्रेय इमे विमिश्रे। मुग्धो न शक्नोति विवेक्तुमेकं धीरोऽवसाने मृतकल्पमिच्छेत्। सत्संगमे श्रीशकथा सुधायाः पानेन अहनि प्रकामं तृप्यन्ति। सत्संगादि द्वारा उपनिषद भगवद गीता आदि श्रवणेन साधु संगमेन दिने एवं सह जनः संतोषं प्राप्नोति, सुखं प्राप्नोति, सात्विकं सुखमस्ति। एतत् कदा, यावत् कालं तस्य सत्संगः अस्ति, सत्संगमः अस्ति। अनन्तरं तु पुनः गृहं प्राप्स्यति। गृहं प्राप्य पुनः गृहजनैः सह सम्यक् भोजनं, मदिरापानं, परिवारेण सह वासः, निद्रा, भोगः। अतः तुष्यति अथ अयं मदिरेक्षणानां। पुनः ततः आगत्य अथ अयं पुरुषः लोकः जनः मदिरादि द्वारा तुष्यति, संतोषं प्राप्नोति। बिंबाधरास्वादनतो निशीथे। रात्रौ बिंबाधरस्वाद द्वारा अर्थात प्रेम प्रणय द्वारा सह सुखं प्राप्नोति। दिने तस्य सुखस्य प्रकारभेदः, रात्रौ सुखस्य प्रकारभेदः। सुखं प्राप्नोति। इदानीं द्वयोः मध्ये पश्यामः चेत् एकं कार्यं कीदृशमस्ति, श्रेयस्वरूपम्, अपरं कार्यं प्रेयस्वरूपम्। अर्थात सर्वेषां जनानां समक्षम् एतद्वयं सदा सर्वदा आगच्छति एव। एवं सुखत्वेन समानभावाः श्रेयस्तथा प्रेयः इमे विमिश्रे। अर्थात मिश्र रूपेण श्रेयः प्रेयः एतौ उभौ अपि समान भावेन सर्वेषां समक्षं सुख रूपेण आगच्छन्ति। श्रेयः अपि सुखं प्रददाति, प्रेयः अपि सुखं प्रददाति। परन्तु मुग्धः विवेक्तुं न शक्नोति। यः मुग्धः अस्ति, मूढः, मोहापन्नः, सः विवेकं कर्तुं न शक्नोति। यः धीरः अस्ति सः विवेकं कर्तुं शक्नोति, सः चिन्तयति। धीरः अवसाने मृतकल्पमिच्छेत्, सः तु किं चिन्तयति, यद्यपि इदानीम् एतत् सुखस्वरूपम् अस्ति परन्तु अन्ततो गत्वा विषरूपम् अस्ति। तदपेक्षया इदानीं कष्टरूपम् अस्ति परन्तु अन्ततो गत्वा सुखरूपम् अस्ति। अतः अवसाने अमृतकल्पम्, अमृतस्वरूपं तदेव सः इच्छति। अतः इदानीं विषयसुखं सर्वं दृष्ट्वा तत्र न पतति इति धीरः। एवं धीरस्य व्याख्या शास्त्रेषु उच्यते। अर्थात मुग्धः मुग्धत्वात् एव एकं श्रेयः न विवेक्तुं शक्नोति।
किंतु संस्कार प्रचयात् मोहवत्वात् सह मोहे अस्ति तस्मात् प्रेयसी एव प्रसज्यते इत्यर्थः। धीरस्तु यदवसाने परिणामे अमृतकल्पमस्ति तदेव इच्छेत् इति अभिप्रायः। वस्तुतः देहादिकारणात् प्रेयः सहजतया स्वाभाविकेन प्रतिप्राणिनं वशीकरोति। देहः इंद्रियाणि मनः एतेषां सर्वेषां स्वभावः अस्ति। अतः देहः रक्षणार्थं तस्य कृते तादृशपदार्थाः आवश्यकाः, मनः तस्य सन्तुष्ट्यर्थं तादृशपदार्थाः आवश्यकाः, बुद्धिः तस्याः सन्तुष्ट्यर्थं तादृशपदार्थाः आवश्यकाः। अतः एतत् सर्वं देहस्य इंद्रियाणां मनसः स्वाभाविकी इच्छा भवति। भगवद्गीतादिकं यदा तदा शृणुमः तदा ईश्वरः एव प्राप्तव्यः इति मनसि इच्छा भवति। यदा किञ्चित् स्वाध्यायं कुर्मः, उपनिषदः अध्ययनं कुर्मः, तदा मोक्षः एव प्राप्तव्यः इति इच्छा भवति। अनन्तरं यदा पुनः कुत्रचित् योगशिबिरमस्ति, मित्राणि वदन्ति योगशिबिरमस्ति, योगशिबिरं गच्छामः, तदा योगविषये सर्वं श्रुत्वा अनन्तरं योगी भवितुम् इच्छा भवति। तदर्थं प्रयासः। कुत्रचित् उत्तमः संगीतकारः, तस्य सभा अस्ति, गत्वा संगीतं शृणोति, आनन्दं प्राप्नोति, मनसि इच्छा भवति संगीतकारः भवामि। अर्थात् अस्माकं पुरतः यत् किमपि आगच्छति सर्वमपि आकर्षणरूपमेव भवति। तत् आकर्षणं प्राप्य तद्रूपेण भवितुं सर्वेषाम् इच्छा भवति। अस्तु सर्वमस्ति, परन्तु तेषु कः संसारे स्थापयति, कः संसारात् बहिर्नयति इति चिन्तनीयं भवति। अर्थात् पश्यतु, अत्र तु हिमालये बहवः योगिनः सन्ति। कदाचित् वयं कस्यचित् एकं पुस्तकं पठामः, तादृशः सिद्धयोगिः एवम् इति सर्वं यदा पठामः तदा वयमपि सिद्धाः भवामः। अस्माकं कृतेपि किञ्चित् चमत्कारं कर्तुं सामर्थ्यं भवेत् इति धिया पुनः प्रातः काले उत्थाय स्नानं कृत्वा योगासनं ध्यानं प्राणायामः अनन्तरं हिमालयम् आगच्छति, अटति सर्वं प्राप्तुम्। अर्थात् अणिमादिसिद्धिं प्राप्तुं तद्विषये श्रुत्वा तत् प्राप्तुं प्रयासः। एवम् एतस्मिन् लोके अस्माकं पुरतः सर्वमपि आगमिष्यति, सर्वं सर्वविधं, तत्र किं स्वीकरणीयम् इति अस्माभिः चिन्तनीयम्। बहु स्पष्टम् उदाहरणम् अस्ति। कुत्रचित् विवाह प्रसंगः यदा भवति तदा भोजनस्य कतिविध वस्तूनि भवन्ति। एकमेकं खण्डं स्वीकरोति चेदपि खादितुं न शक्नोति, तावन्ति वस्तूनि सन्ति। इदानीं सर्वाणि उत्तमानि, सर्वेषामपि एकं पृथक् आकर्षणं भवति, परन्तु स्वास्थ्यस्य कृते किं योग्यम् इति दृष्ट्वा खादनीयं भवति। पदार्थाः बहवः सन्ति पुरतः, यदिच्छति यथेष्टं स्वीकर्तुं शक्नोति, परन्तु किं स्वीकर्तव्यं तत्र तु अस्माकं स्वास्थ्यानुगुणम् अस्माभिः चिन्तनीयं भवति। तथैव एतस्मिन् जगति वस्तुतः स्वास्थ्यार्थं किम् आवश्यकम् इति अस्माभिः चिन्तनीयं भवति। आहत्य अभिप्रायः कः अस्ति? यत्र कुत्रापि गच्छामः तत्र तद्विषये श्रुत्वा तदेव प्राप्तुं प्रयासं कुर्मः। आहत्य गृहं प्राप्य परिवारस्य यदा उत्तरदायित्वम् आगच्छति तदा धनार्जनाय प्रयासं कुर्मः। धनं दत्त्वा शिबिरं गतवन्तः, शिबिरानन्तरं पुनः अग्रे तदेव तत्र तिष्ठामः चेत् परिवारस्य पोषणं न शक्यते।
अतः कथासु गच्छामः, सत्संगेषु यदा भवामः तदा सत्संगविषये, गृहमागच्छामः तदा गृहविषये, एवं कौटुम्बिकं, दैहिकं, मानसिकं, बौद्धिकं, एतत् सर्वं विविधं सुखं प्राप्तुं मनः तत् विषयं प्रति धावति इति सर्वेषां सामान्यमस्ति। अतः उक्तं श्रेयश्च प्रेयश्च मनुष्यमेतः, एतौ द्वौ मनुष्याणां समक्षम् आगच्छतः एव इति। यथा हंसः नीरक्षीर विवेकं करोति तथैव अत्रापि तौ संपरीत्य विविनक्ति इति सः धीरः। यथा वयं वस्तूनि क्रीणीमः तदा वस्तु स्वीकृत्य सम्यक् तस्य परीक्षणं कुर्मः, तद्विषये सम्यक् विचारं कुर्मः, तथैव जगति यत् व्यवहारं कुर्मः तद्विषये अपि अस्माभिः सम्यक् परीक्षणं करणीयं, सम्यक् विचारः करणीयः, विवेकपूर्वकं व्यवहारः भवेत्। अति उष्णं पात्रं ज्वलन्तं दहन्तं काष्ठं वा यदा वयं स्वीकुर्मः तदा किं कुर्मः? संदंशिकायाः उपयोगं कुर्मः, येन हस्तः दग्धः न भवेत्, न ज्वलेत्, एवं साधनस्य उपयोगं कुर्मः। तथैव जीवने व्यवहाराय यत्र यत्र आवश्यकं भवति तत्र तत्र तादृश साधनस्य उपयोगद्वारा तावदेव स्वीकरणीयं भवति, न तु अत्यधिकं। सर्वत्र जागरूकतया व्यवहारः करणीयः। तस्मादत्र उच्यते श्रेयो हि धीरः प्रेयसः अभिवृणीते। मानव देहे प्रेयः तु प्रकृत्या प्राप्ता अस्ति, स्वाभाविकतया अस्ति, न केवलं मानवदेहे, सर्वदेहेषु, परन्तु मानवस्य विषये एव उपदेशः अस्ति। देवाः तु सन्तुष्टाः सन्ति, सुखं प्राप्य, तेषां किमपि कष्टं नास्ति, संसारात् किमर्थं बहिर्गच्छेयुः, तेषां कृते एषः एतद् ज्ञानं नास्ति। एतद् ज्ञानं तु मनुष्याणां कृते अस्ति। यः जन्मतः आरभ्य निरन्तरं सः यथा घरट्टस्य बलिवर्धः इव, कोलुका बैल इव, घरट्टस्य बलिवर्धः इव पिष्ट गोधूमचूर्णपेषणयन्त्रं भवति खलु, तथा पेषणयन्त्रस्य प्राचीनकाले बलिवर्धाः भवन्ति स्म, ते एव घरट्टं चालयन्ति स्म। तद् बलिवर्धाः इव जन्मतः आरभ्य देह त्यागपर्यन्तम् अस्माभिः कथं परिश्रमः क्रियते, अर्थात् किमर्थं? यतः बुभुक्षा पिपासा एतत् सर्वं सर्वेषां कृते सहज अस्ति, तदर्थं प्रयासः करणीयः। परन्तु विवेकी यद् आवश्यकं कर्तव्यपालनाय तत् तावत् मात्रायां करोति, न तु यथा केचन किं कुर्वन्ति, तथार्जयन्ति अर्जयन्ति अर्जयन्ति इत्युक्ते तेषाम् आगामिनी 10 सन्ततिः सुखेन किमपि अकृत्वा भोगं कुर्यात् तावत् पर्याप्तमस्ति, तथापि कुत्रापि स्थगनं नास्ति। अस्ति, लक्ष्मी अस्ति, भवतु, आगच्छतु, परन्तु आत्मनः कल्याणाय अपि विचारः तु करणीयः सर्वेषां कृते, तद् न भवति। आहत्य सर्वेषां मनुष्याणां पुरतः एतत् स्वाभाविकतया आगच्छति। एतयोः मध्ये यः विचारपूर्वकं विवेकपूर्वकं व्यवहारं करोति तादृशजनेषु हे नचिकेताः त्वम् असि इत्यर्थः इति अभिप्रायः यमराजस्य। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। धन्यवादः स्वामी। नमस्ते। नमस्ते। ओम। नमस्ते। धन्यवादः।
नमस्ते स्वामी जी। नमस्ते नमस्ते। नमः महोदय। ओम धन्यवादः। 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 नमस्कारः स्वामी। नमस्कारः। अत्र प्रेयसः इति पञ्चमी विभक्तौ अस्ति खलु? आम्। यदि षष्ठां विभक्तौ अपि भवति, यदि प्रेयसः अपेक्षया अपेक्षया इति पदस्य उपयोगं करोति तर्हि षष्ठ्यां भविष्यति, अन्यथा प्रेयसः प्रेयः इत्यस्मात् इति। अस्तु, धन्यवादः स्वामीजी। अस्तु तर्हि मिलामः। धन्यवादः। शुभदिनम्। ओ धन्यवादः। ओ ओम।